तृतीयम् अन्नपूर्णास्तोत्तरम् ॐ अन्नपूर्णाय नमः ॐ शिवायै नमः ॐ देव्यै नमः ॐ भीमायै नमः ॐ पुष्ट्यै नमः ॐ सरस्वत्यै नमः ॐ सर्वज्ञायै नमः ॐ पार्वत्यै नमः ॐ दुर्गाय नमः ॐ शर्वाण्यै नमः ॐ शिववल्लभाय नमः ॐ वेदवेद्याय नमः ॐ महाविद्याय नमः ॐ विद्यादात्र्यै नमः ॐ विशारदाय नमः ॐ कुमार्यै नमः ॐ त्रिपुराय नमः ॐ बालाय नमः ॐ लक्ष्म्यै नमः ॐ भयहारिण्यै नमः ॐ भवान्य नमः ॐ विष्णुजनन्य नमः ॐ ब्रह्मादिजनञ्जय नमः ॐ गणेशजनञ्जयी नमः ॐ शक्ज नमः ॐ कुमारजन नमः ॐ शुभाय नमः ॐ भोगप्रदायै नमः ॐ भगवत्यै नमः ॐ भक्ताभीष्टप्रदायिन् नमः ॐ भवरोगहराय नमः ॐ भव्यायै नमः ॐ शुभ्रायै नमः ॐ परममङ्गलायै नमः ॐ भवान्यै नमः ॐ चञ्चलाय नमः ॐ गौर्यै नमः ॐ चारुचन्द्रकलाधरायै नमः ॐ विशालाक्षी नमः ॐ विश्वमतायै नमः ॐ विश्ववन्द्यायै नमः ॐ विलासिन्धय नमः ॐ आर्यायै नमः ॐ कल्याणनिलयाय नमः ॐ रुद्राण्यै नमः ॐ कमलासनायै नमः ॐ शुभप्रदायै नमः ॐ शुभायै नमः ॐ अनन्तायै नमः ॐ मत्तपेनपयोधराजय नमः ॐ अम्बायै नमः ॐ सम्भारमथञ्जय नमः ॐ मृडान् यै नमः ॐ सर्वमङ्गलायै नमः ॐ विष्णुसङ्गेलिताय नमः ॐ सिद्धायै नमः ॐ ब्रह्माण् नमः ॐ सुरसेवितायै नमः ॐ परमानन्ददाय नमः ॐ शान्त्यै नमः ॐ परमानन्दरूपिण्यै नमः ॐ परमानन्दजनन्य नमः ॐ परमानन्दप्रदायै नमः ॐ परोपकारनिरतायै नमः ॐ परमायै नमः ॐ भक्तवत्सलायै नमः ॐ पूर्णचन्द्राभवदनाय नमः ॐ शुकायै नमः ॐ शुभलक्षणसम्पन्नाय नमः ॐ शुभानन्दगुणार्नवाय नमः ॐ शुभसौभाग्यनिलयायै नमः